मंगलमूर्तये नमः। ओम प्रणम्य शिरसां देवां गौरीपुत्रं विनायकं भक्तावासम् अस्मरे नित्यम् आयुष्यकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रचतुर्धकं लम्बोदरं पञ्चमं च खष्टं विकट एव च षट्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं सिद्धालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्ध्यः यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं वरं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं खड्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः श्री संकट नाशन गणेश स्तोत्रम् इति सम्पूर्णः।